ॐ नमो भगवते रुद्राय। ॐ नमस्ते रुद्रमन्यव उतो तैषवे नमः। नमस्ते अस्तु धन्वने बाहुभ्यामुत ते नमः। या तैषः शिवतमा शिवं बभूवते तनुः। शिवाचरव्या या तपतया नो रुद्रमृडया। या ते रुद्रशिवा तनूरघोरा पापकाशिनी। तया नस्तनुवासन्तमया गिरिशन्ताभिशाकसीः। यामिषुं गिरिशन्तहस्तेऽभिवर्ष्यस्तवे। शिवाङ्गिरित्रतां कुरु माहिगुंसि पुरुषं जगतो। शिवेन वचसा त्वा गिरिशाच्छा वदामसि। यदा नः सर्वमिज्जगदयक्ष्मगुं सुमना असतो। अध्यवोचदधिवक्ता प्रथमो दैव्यो विशको। अहीगुश्च सर्वाञ्जम्भयन् सर्वाश्च यातु धान्यः। असौ यस्ताम्रो अरुणवत बभ्रुस्सु मङ्गलः। ये चेमागुं रुद्रा अभितो दुक्षुश्रिता सहस्रशो वैशागुं हेडयीमहे। असव्यो वसत्पतिनीलग्रीवो विलोहितः। उतैनं गोपा अदृशन्नदृशन्नुदहार्यः। उतैनं विश्वाभूतानि सदृष्टो मृडयातिनः। नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीरुषे। अथो ये अससत्त्वानो हन्तेभ्यो करन्नमः। प्रमुञ्च धन्वनस्त्ववयोरार्त्नियोर्ध्यां। याश्च ते हस्त इषवः पराता भगवो वप। अवतत्यदनुस्त्वगुं सहस्राक्षशते शुधे। निशीर्य शिल्याणां मुखा शिवो नः सुमना भवां। विज्यं धनुःकपद्धिनो विशल्यो बाणवागुम् उताम्। अनेसन्नस्येषव आबुरस्य निषङ्घतिः। या ते हेतिर्मीडुष्टमहस्ते बभूवते धनुः। तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुजा। नमस्ते अस्त्वायुधाय नातताय दृष्णवे। उभाभ्यामुत ते नमो बाहुभ्यां तव धन्वने। परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः। अथो यशुदिस्तवारे अस्मन्निदेहितं। शम्भवे नमः। नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। नमो हिरण्यवाहवे सेनान्ये दिशाञ्च पतये नमो। नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो। नमः सस्पिञ्जराय त्विषीमते पथीनां पतये नमो। नमो बब्लुसाय विव्याधिनेन्नानां पतये नमो। नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो। नमो भवस्य हेत्यै जगतां पतये नमो। नमो रुद्राय तताविने क्षेत्राणां पतये नमो। नमः सूताय हन्त्याय वनानां पतये नमो। नमो रोहितायस्तपतये वृक्षाणां पतये नमो। नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो। नमो भुवन्तये वारिवस्कृताय औषधीनां पतये नमो। नमो उच्छैर्घोषाय क्रन्धयते पत्तीनां पतये नमो। नमः कृष्णवीताय धावते सत्त्वनां पतये नमः। नमः सहमानाय निव्याधिन आव्याधिनीनां पतये नमो। नमः ककुभाय निषङ्गिने स्तेनानां पतये नमो। नमो निषङ्गिन श्रुतिमते तस्कराणां पतये नमो। नमो वञ्चते परिवञ्चते स्तायूणां पतये नमो। नमो निचेरवे परिचरायारण्यानां पतये नमो। नमः श्रुकाविभ्योचिकागुं सद्यो मुष्णतां पतये नमो। नमोऽस्ति मध्यो नक्तञ्चरभ्यप्रकुन्तानां पतये नमो। नम उष्णीशिने गिरिचराय कुलुञ्चानां पतये नमो। नम इषुमद्यो दन्वाविभ्यश्च वो नमो। नम आतन्वान्येभ्यः प्रतिदधानेभ्यश्च वो नमो। नम आयश्चद्यो श्रियद्भ्यश्च वो नमो। नमोऽस्यद्यो विद्यद्भ्यश्च वो नमो। नम आसीनेभ्यश्च यानेभ्यश्च वो नमो। नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो। नमस्तिष्ठद्भ्यो दावद्भ्यश्च वो नमो। नमः सभाभ्यः सभापतिभ्यश्च वो नमो। नमो अश्वेभ्यो अश्वपतिभ्यश्च वो नमः। नम आव्याधिनीभ्यो विविध्यन्तेभ्यश्च वो नमो। नम उगणाभ्यस्तृगुंहतेभ्यश्च वो नमो। नमो कृत्सेभ्यो कृत्सपतिभ्यश्च वो नमो। नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो। नमो गणेभ्यो गणपतिभ्यश्च वो नमो। नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो।
नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथेभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः क्षत्रुभ्यः सङ्गृहीतृभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्ठेभ्यो निषादेभ्यश्च वो नमो नम इषुकृद्भ्यो धन्वकृद्भ्यश्च वो नमो नमो मृगयुभ्यस्वनिभ्यश्च वो नमो नमः स्वभ्यस्वपतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च व्युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिपिविष्ठाय च नमो मीरुष्टमाय चेषुमते च नमो रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवृद्वने च नमो अग्र्याय च प्रथमाय च नमः आसवे साजिराय च नमः सेघ्र्याय च सेभ्याय च नम ऊर्म्याय च वस्मन्याय च नमः स्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च पगल्बाय च नमो जगन्याय च बुद्ध्याय च नमः सौभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नम उर्वर्याय च खल्याय च नमः श्लोक्याय च वसान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुसेनाय च आसुरथाय च नमः सूराय च वभिन्दते च नमो वर्मिने च वरूधिने च नमो बिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो दृष्णवे च प्रमृचाय च नमो दूताय च प्रहिताय च नमो निशङ्खिने शेषुधिमते नमस्तीक्ष्णे शवे च युधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पत्याय च नमः काट्याय च नीप्याय च नमः सोऽध्याय च सरस्याय च नमो नाध्याय च वैसन्ताय च नमः कोप्याय च वट्याय च नमो वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नम ईद्र्याय च तप्याय च नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय चारुणाय च नमः सङ्गाय च पशुपतये च नम उग्राय च भीमाय च नमो अग्रे वधाय च धूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तेऽध्याय च कूल्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आतार्याय च लाध्याय च नमः शस्प्याय च फेन्याय च नमः सिकत्याय च प्रवाह्याय च नम इरण्याय च प्रपथ्याय च नमः किगुंचिलाय च क्षयनाय च नमः कपर्दिने चुपुलस्तये च नमो गोष्ट्याय च गृह्याय च नमस्तल्प्याय च गेह्याय च नमः काट्याय च गह्वरेष्ठाय च नमो हृदयाय च निवेष्ट्याय च नमः पागुंसव्याय च रजस्याय च नमः शुष्क्याय च हरित्याय च नमो लोप्याय चोलप्याय च नम ऊर्व्याय च सोर्म्याय च नमः पर्ण्याय च पर्णसिद्ध्याय च नमो पगुरमाणाय च विघ्नते च नम आखिरते च प्रखिरते च नमो वक्किरिकेभ्यो देवानागुमृतयेभ्यो नमो दिक्षीणकेभ्यो नमो विचिन्वत्केभ्यो नम आनिर्हतेभ्यो नम आमीवत्केभ्यः द्रापे अन्धसस्पते धरिध्रन्नीललोहितां येषां पुरुषाणामेषां पशूनां माभिर्मा रोमो येषां किञ्चना ममतु या ते रुद्रशिवा तनोः शिवा विश्वाह भेषजी शिवा रुद्रस्य भेषजी तयानो मृडजीवसे इमागुं रुद्राय तवसे कबद्धिने क्षयद्वीराय प्रवरामहे मतिं यदा नस्यमसद्विपदे सुतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरं मृडाणो तनो मयस्कृति क्षयद्वीराय नमसा विधेमते यच्चञ्चयोश्च मनुराय चे पिता तदस्यामतौ रुद्रप्रणीतौ मानो महान्तमुतमानो अर्भकं मानवुक्षन्तमुतमानवुक्षितं मानो वधे पितरं मोतमातरं प्रिया मानस्तनुवो रुद्ररीरिषः मानस्थोकेतनये मान आयुषिमानो गोषुमानो अश्वेषु रीरिषः वीरान्मानो रुद्रभामितो वधीर्हविष्मन्तो नमसा विधेमते
आरात्ते घोऽग्नवतपुरुषग्ने क्षयद्वीराय सुं नमस्मेथे अस्तु रक्षा च नो अधिश देव ब्रूहि यदा च नः शर्म यच्चद्विवरः स्तुहि श्रुतं गर्तसदैयुवानं मृगन्नभेमुपहन्तुमुग्रं मृडाचरित्रे रुद्धस्तवानो अन्यन्ते अस्मन्निवपन्तु सेनाः परिणो रुद्धस्य हेतुर्वृणक्तु परित्वेषस्य दुर्मतिरघायोः अवस्थिरा मगपद्यस्तनुष्वमीड्वस्तोकायतनयाय मृडया मीडुष्टमशिवतमसि वो नः सुमना भव परमे वृक्ष आयुधन्निधाय कृत्यं वसान आचर पिनाकं बिभ्रदागहीं विकिरतविलोहितनमस्ते अस्तु भगवः यास्ते सहस्रगुं हेतयोन्यमस्मन्निवपन्तु ताः सहस्राणि सहस्रधा बाहुवोस्तव हेतयः तासामीशानो भगवत्पराचीना मुखाकृतिं सहस्राणि सहस्रशो ये रुद्रा अधिभूम्यां तेषागुं सहस्रयोजने वदन्वानि तन्मसि अस्मिन् महत्यर्णवेऽन्तरिक्षे भव अधि नीलग्रीवासितिकण्ठाः सर्वा अधः क्षमाचराः नीलग्रीवासितिकण्ठा दिवगुं रुद्रा उपसृताः ये वृक्षेषु सस्मिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विसिकाशक्कपर्धिनः ये अन्नेषु विव्यध्यन्ति पात्रेषु पिबतो जनानो ये पदां पतिरक्षय ऐलवृधा यव्युदः ये तेद्दानि प्रसरन्ति शुकावन्तो निशङ्किनः ययेतावन्तश्च भूयागुंसश्च दिशो रुद्रावितस्तिरे तेषागुं सहस्रयोजने वदन्वानि तन्मसि नमो रुद्रेभ्यो ये पृथिव्याय्येऽन्तरिक्षे ये दिवि येषामन्नं वातो वर्षमिश्वस्तेभ्यो दश प्रासेद्दशं दक्षिणा दश प्रतीशेर्दशो दीशेर्दशोर्ध्वास्तेभ्यो नमस्ते नो मृडयन्तु तेयं दिस्मो यश्च नो द्वेष्टितं वो जम्बे दधामि त्र्यम्बकयजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धना मृत्योर्मुक्षीयमामृतातु यो रुद्रो अग्नौ यो अप्सुयवोषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु तमुष्टु हि यस्विशुसुदन्वायो विश्वस्य क्षयति भेषजस्य यक्ष्वा महेशौ मनसा रुद्रन्नमो ओभिर्देवमस्रन्धुवस्य अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्वे एषु जोयगुं शिवाभिमर्शिनः एते सहस्रमयितं पाशा मृत्यो मर्त्याय हन्तवे तान् यज्ञस्य माया सर्वान् वैजामहे मृत्यवे स्वाहा ॐ नमो भगवते रुद्राय विष्णवे मृत्युर्मे पाहि प्राणानां घ्रन्धिरसुरुद्रो मा विशान्तकः तेनान्नेन आप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि सदा शिवो ॐ शान्तिः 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 ॐ आज्ञा विष्णो सजोषसेमा वर्धन्तु वाङ्गिरः द्युम्नैर्वाजेभिरागतं वायश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसुतिश्च मे दीतिश्च मे कृतश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे श्रोतिश्च मे शुभश्च मे प्राणश्च मे पाणश्च मे व्यानश्च मे सुश्च मे चित्तञ्च म आदितञ्च मे वाक्च मे मनश्च मे सुतुश्च मे स्वत्तञ्च मे दक्षश्च मे बलञ्च म ओजश्च मे सहश्च म आयुश्च मे जरा च आत्मा च मे तनोश्च मे शर्म च मे वर्म च मेऽङ्गानि च मे स्तानि च मे पुरोगुंस च मे शरीराणि च मे ज्यैष्ठ्यञ्च म आधिपत्यञ्च मे मन्युश्च मे वामश्च मे मश्च मे अम्बश्च मे जेमा च मे महिमा च मे वरिमा च मे प्रतिमा च मे वर्ष्मा च मे द्राव्या च मे वृद्धञ्च मे वृद्धिश्च मे सत्यञ्च मे श्रद्धा च मे जगश्च मे धनञ्च मे वशश्च मे तिशश्च मे क्रीडा च मे मोदश्च मे जातञ्च मे जनिष्यमानं च मे सूक्तञ्च मे सुकृतञ्च मे वित्तञ्च मे वेद्यञ्च मे भूतञ्च मे भोषश्च मे सुगञ्च मे सुपदञ्च म रुद्धञ्च म रुद्धिश्च मे क्लुप्तञ्च मे कृप्तिश्च मे मतिश्च मे सुमतिश्च मे शञ्च मे मयश्च मे प्रियञ्च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भद्रञ्च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणं च मे यन्ता च मे धत्ता च मे क्षेमश्च मे धृतिश्च मे विश्वञ्च मे महच्च मे संविच्च मे ज्ञातञ्च मे सोश्च मे प्रसोश्च मे क्षीरञ्च मे लयश्च मृतञ्च मे यक्ष्मञ्च मे नामयश्च मे जीवातुश्च मे दीर्घायुत्वञ्च मे नमित्तञ्च मे भयं च मे सुखं च मे शयनं च मे शोषा च मे सुदिनं च मे ऊर्च मे सुनृता च मे पयश्च मे रसश्च मे कृतञ्च मे मधु च मे सग्धिश्च मे सपीतिश्च मे कृतिश्च मे वृष्टिश्च मे जैत्रञ्च मे उद्वद्यञ्च मे रयश्च मे रायश्च मे पुष्टञ्च मे पुष्टिश्च मे विभुच मे प्रभुच मे भौच मे भूयश्च मे पूर्णञ्च मे पूर्णतरञ्च मे कुतुश्च मे कूयवाश्च मे नञ्च मे कुच मे व्रेहयश्च मे यवाश्च मे माशाश्च मे तिलाश्च मे मद्घाश्च मे कल्वाश्च मे गोधूमाश्च मे मसुराश्च मे प्रियङ्गवश्च मे श्यामाकाश्च मे नीवाराश्च मे
अस्मा च मे मृत्तिका च मे गिरयश्च मे पर्वताश्च मे सिगताश्च मे वनस्पतयश्च मे हिरण्यञ्च मे यश्च मे शीसञ्च मे त्रिपुश्च मे श्यामञ्च मे लोहञ्च मे अग्निश्च मे आपश्च मे विरुदश्च मे ओषधयश्च मे कृष्णपत्यञ्च मे ग्राम्याश्च मे पशव आरण्याश्च यज्ञेन कल्पन्ता वित्तञ्च मे वित्तिश्च मे भूतञ्च मे भूतिश्च मे वसुष मे वसतिश्च मे कर्म च मे शक्तिश्च मे अर्धश्च मे एमश्च मे इतिश्च मे गतिश्च मे अग्निश्च मे इन्दश्च मे सोमश्च मे इन्दश्च मे सविता च मे इन्दश्च मे सरस्वती च मे इन्दश्च मे पूषा च मे इन्दश्च मे बृहतिश्च मे इन्दश्च मे मित्रश्च मे इन्दश्च मे वरुणश्च मे इन्दश्च मे त्वष्ठा च मे इन्दश्च मे धाता च मे इन्दश्च मे विष्णुश्च मे इन्दश्च मे चिनो च मे इन्दश्च मे मरुतश्च मे इन्दश्च मे विश्वे च मे देवा इन्दश्च मे पृथिवी च मे इन्दश्च मे अन्तरिक्षञ्च मे इन्दश्च मे द्यौश्च मे इन्दश्च मे दिशश्च मे इन्दश्च मे मूर्धा च मे इन्दश्च मे प्रजापतिश्च मे इन्दश्च मे आगुंसुश्च मे रश्मिश्च मेधाभ्यश्च मेधिपतिश्च वागुंसुश्च मेऽन्तर्यामश्च म इन्द्रवायवश्च मे मैत्रावरुणश्च म आसुनश्च मे प्रतिपस्तानश्च मे शुक्रश्च मे मन्ती च म आग्रयणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च मृतुग्रहाश्च मे तिग्राह्याश्च म इन्द्राग्नश्च मे वैश्वदेवश्च मे मरुत्वतीयाश्च मे माहेन्द्रश्च म आदित्यश्च मे सावित्रश्च मे सारस्वतश्च मे पौष्णश्च मे पात्नीवतश्च मे हार्योजनश्च मे यद्मश्च मे बर्हिश्च मे वेदिश्च मे दिष्ण्याश्च मे सुषश्च मे सवसाश्च मे घ्रावाणश्च मे सुरचुर्वाश्च मे दिशवने च मे ध्रुवणकलशश्च मे वायुव्याञ्च मे पूतवृश्च मे आदवनीयश्च मे आग्नेहेन्द्रञ्च मे हविर्दानञ्च मे गृहाश्च मे सदश्च मे पुरोडाशाश्च मे पशिताश्च मे ववृतश्च मे स्वगाकारश्च मे अग्निश्च मे घर्मश्च मेऽर्कश्च मे सूर्यश्च मे प्राणश्च मे श्वमेधश्च मे पृथिवी च मे दितिश्च मे दितिश्च मे द्यौश्च मे शक्वरीरङ्गुलयोदिश्च मे यज्ञेन कल्पन्तामृक्च मे साम च मे स्तोमश्च मे युजुश्च मे दीक्षा च मे तपश्च मृतञ्च मे व्रतञ्च मे होरात्रयोः दृष्ट्या बृहद्रतन्तरे च मे यज्ञेन कल्पेतां गर्भाश्च मे वत्सा च मे त्रयविच्च मे त्रयवी च मे दित्यवाच्च मे दित्यौही च मे पञ्चाविच्च मे पञ्चावी च मे त्रिवत्सश्च मे त्रिवत्सा च मे तुर्यवाच्च मे तुर्यविही च मे पष्टवाच्च मे पष्टौही च मोक्षा च मे वशा च मृषवश्च मे वेहश्च मे नड्वाञ्च मे धेनुश्च मे आयुर्यज्ञकल्पतां प्राणो यज्ञकल्पतामपानो यज्ञेन कल्पतां यानो यज्ञेन कल्पतां चक्षुर् यज्ञेन कल्पतागश्रोत्रै यज्ञेन कल्पतां मनो यज्ञेन कल्पतां वा यज्ञेन कल्पतामात्मा यज्ञेन कल्पता यज्ञो यज्ञेन कल्पताम् एका च मे तिस्सच्च मे पञ्च च मे सप्त च मे नव च मे एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च मे एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे एकत्रिंशच्च मे त्रयस्त्रिंशच्च मे चतुर्दश्च मेष्ठौ च मे द्वादश च मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मेष्ठाविंशतिश्च मे द्वात्रिंशच्च मे षट्त्रिंशच्च मे चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मेष्ठा चत्वारिंशच्च मे वायश्च प्रसवश्चाप्यजश्च कतश्च शुभश्च मोर्धा च व्यस्नियश्चान्त्यायनश्चान्त्यश्च भुवनश्च भुवनश्चाधिपतिश्च इडा देवहुर्मनुर्यज्ञनिर्बृहस्पतिरुक्तामदानि सुगुंससद्विश्वे देवास्सोक्तवाच पृथिवीमातर्मा माहिगुंसेर्मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमतीं देवेभ्यो वाचमुद्यासुगुं शुश्रूषेण्या मनुष्येभ्यस्तं मा देवा अवन्तु शोभायै पितरोऽनुमदन्तु ॐ शान्तिः शान्तिः शान्तिः।